Hello everyone. Today I am chanting Hmm. Srimad Bhagavad Gita. Srimad Bhagavad Gita अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं शततयुक्ता ये भक्ताः स्वां पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगमित्तमः श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयो मेताः ते मे युक्ततमा मताः ये त्वक्षरमनिर्देश्यम् व्यक्तं पर्युपासते सर्वत्र सर्वत्र समभूत सर्वत्र सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषामव्यक्तं पर्युपासते अव्यक्ता हि तदिर्दुःखं देहवद्भिर्वाप्यते